स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं प्रत्ययाः इति विषये पठन्तः स्मः। प्रत्ययाः शब्दस्य धातोः वा अन्ते ये शब्दांशाः प्रयुज्यन्ते ते प्रत्ययाः। प्रत्ययाः कतिविधाः इति पूर्वकक्षायां पठितवन्तः। कृदन्ताः, तद्धिताः, स्त्रीप्रत्ययाः, क्रियासु प्रयुज्यमानाः प्रत्ययाः कृदन्ताः भवन्ति, शब्देषु प्रयुज्यमानाः प्रत्ययाः तद्धिताः भवन्ति। स्त्रीप्रत्ययाः येषां पुल्लिङ्गस्य स्त्रीत्वविवक्षायां प्रयुज्यमानाः प्रत्ययाः स्त्रीप्रत्ययाः भवन्ति। शत्रुप्रत्ययं पठन्तः स्मः। My dear students, welcome to online classes. We are studying Shatru Pratyaya. Pratyayas are the one which is added at the end of the word, by adding which it changes the meaning of the word, and we need pratyayas for the effective communication. We are studying Shatru Pratyaya. Shatru tells, it makes the word adjective, and Shatru Pratyaya also used in present continuous tense form. When it is used as an adjective, you have to find out always the noun. So if the noun is in Pullinga, Shatru Pratyaya also will be in Pullinga. If it is in Strilinga, Shatru Pratyaya comes in Strilinga. And if it is Napumsakalinga, Shatru Pratyaya changes into Napumsakalinga too. In the previous class, we have studied Shatru Pratyaya in the Pullinga. Just like Patan Balakaha, Patantam Balakam, Patatha Balakena, पठते बालकाय, पठतः बालकात्, पठतः बालकस्य, पठति बालके. How to use it? We have studied thoroughly. We had the exercises too. Just for recapitulation, I will give some examples. Tatra पठन् बालकः अस्ति. There is a student who is studying. अध्यापकः पठन्तं बालकम् आह्वयति. पठता बालकेन पाठः लिखितः. माता पठते बालकाय क्षीरं ददाति. पठतः बालकात् मार्गं पृच्छति. पठतः बालकस्य नाम देवदत्तः. पठति बालके पिता स्निह्यति. Like this you can use. Now पठन् इति पठत् शब्दं भवन्तः पुल्लिङ्गे जानन्ति. पठन् पठन्तौ भवत् शब्दवत्. भवान् भवन्तौ भवन्तः. Like that. पठन् पठन्तौ पठन्तः, पठन्तं पठन्तौ पठतः, पठता पठद्भ्यां पठद्भिः, पठते पठद्भ्यां पठद्भ्यः, पठतः पठद्भ्यां पठद्भ्यः, पठतः पठतोः पठतां, पठति पठतोः पठत्सु. हे पठन्, हे पठन्तौ, हे पठन्तः. Today we will learn it in Strilinga and Napumsakalinga. In Strilinga it is very easy, just like Nadi Shabda. You have studied Ikaranta Strilinga Nadi Shabda. Just to help you, first don't look at their Patanti and Balika is given. Just listen the Nadi Shabda. Like that you can also say Patat in Shatru Pratyasya Strilinga. Nadi Nadyau Nadyah, Nadim Nadyau Nadihi, Nadya Nadibhyam Nadibhihi, Nadyai Nadibhyam Nadibhyah, Nadyaha Nadibhyam Nadibhyah,
नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु हे नदी हे नद्यौ हे नद्यः एवमेव पठन्ति नदी नद्यौ नद्यः पठन्ति पठन्त्यौ पठन्त्यः पठन्तीं पठन्त्यौ पठन्तीः पठन्त्या पठन्तीभ्यां पठन्तीभिः पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः पठन्त्याः पठन्त्योः पठन्तीनां पठन्त्यां पठन्त्योः पठन्तीषु हे पठन्ति हे पठन्त्यो हे पठन्त्यः means this girl is studying girl पठन्ती बालिका उद्याने पठन्ती बालिका अस्ति पठन्तीं बालिकां माता आह्वयति पठन्त्या बालिकया कविता रचिता पठन्त्यै बालिकायै सखी लेखनीं ददाति पठन्त्याः बालिकायाः पुस्तकं स्वीकरोति पठन्त्याः बालिकायाः नाम रुचिरा वर्तते पठन्त्यां बालिकायां समाजः तुष्यति अवगतम् एवं you can use it in strilinga now we will see it in napumsakalinga in napumsakalinga it runs like jagat shabda jagat jagati jaganti jagat jagati jaganti remaining is like bhavat shabda and pullinga जगतः जगद्भ्यां जगद्भिः जगते जगद्भ्यां जगद्भ्यः जगतः जगद्भ्यां जगद्भ्यः जगतः जगतोः जगतां जगति जगतोः जगत्सु इति भवति पतत् पतत् फलं पतति फले पतन्ति फलानि अवगतम् अन्यत् सर्वं समानम् एव भवति you might have heard the very famous shloka नमन्ति फलिनो वृक्षाः नमन्ति गुणिनो जनाः शुष्कवृक्षाश्च मूर्खाश्च न नमन्ति कदाचन फलिनः वृक्षाः फली वृक्षः फलिनौ वृक्षौ फलिनः वृक्षाः वृक्षाः इत्यस्य विशेषणं फलिनः भवन्ति फलिनः इति बहुवचने अस्ति जनाः गुणीजनः गुणिनौ जनौ गुणिनः जनाः इति भवति इदानीं कानिचन उदाहरणानि पश्यामः शत्रुप्रत्ययं योजयित्वा वाक्यपूर्तिं कुरुत my dear boys my sincere advice is to you always find out the visheshya because almost all the shatru pratyas are used as visheshanas when it is used as visheshanas then finding out the visheshya will help you to find out whether it is in ekavachana dvivachana or bahuvachana and even sometimes the kriya padas will help you understood let us see dash dhavakaha यशः प्राप्नुवन्ति अत्र विशेष्यम् अस्ति धावकाः धावकाः इति पुल्लिङ्ग बहुवचने अस्ति तस्मात् धावन् धावकः धावन्तौ धावकौ धावन्तः धावकाः so the answer will be धावन्तः धावकाः यशः प्राप्नुवन्ति वस्त्राणि डैश रजकः श्रान्तः भवति so finding out the visheshya is the very important thing for you many of you what the mistake you do is you see the first word that is that is the visheshya you think no who is here
रजकः इति अस्ति. सो वस्त्राणि नी यू शुड नो धातुस् आल्सो वेरी वेल. नी धातुः किं भवति लट्लकारे नयति नयतः नयन्ति इति भवति. तस्मात् रजकः मीन्स धोबी. Understood? So that is वस्त्राणि नयन् रजकः श्रान्तः भवति. जलं डैश तृषार्तौ सन्तुष्टौ स्तः. तृषार्तौ सन्तुष्टौ जलं पिबन्तौ. The answer is पिबन्तौ. पाधातुः अस्ति. पिबति पिबतः पिबन्ति पिबन् सन्तुष्टः पिबन्तौ सन्तुष्टौ इति भवति. कथां डैश महिला शिशुं शाययति. महिला इति द्रष्टव्यं. महिला इति स्त्रीलिङ्गे अस्ति मुख्यं. श्रु कथां अत्र पश्यन्तु शायेति निच्. तस्मात् शृण्वन्ति इति न भवति श्रावयन्ति. कथां श्रावयन्ति महिला शिशुं शाययति. अन्तिमं कार्यं डैश स्त्रियः गीतं गायन्ति. कृ किं भवति करोति कुरुतः कुर्वन्ति इति भवति. कार्यं स्त्रियः इति स्त्रीलिङ्गे बहुवचने अस्ति. कुर्वन्ती स्त्री कुर्वन्त्यौ स्त्रियः कुर्वन्तीः स्त्रियः. कार्यं कुर्वन्त्यः स्त्रियः गीतं गायन्ति. एवं भवेत्. अधोलिखितवाक्येषु रेखाङ्कितपदानि शुद्धमुत्तरं प्रदत्तेभ्यः विकल्पेभ्यः चित्वा लिखत. Same pattern questions will come in your exam, my dear students. कथां श्रु अधिकं शत्रु महिलाः ज्ञानं लभन्ते. Here you have to observe महिलाः बहुवचने अस्ति. शृण्वन् पुल्लिङ्गे अस्ति. शृण्वन्ति even though it is in स्त्रीलिङ्ग अत्र महिलाः बहुवचने अस्ति. तस्मात् शृण्वन्त्यः. कथां शृण्वन्त्यः महिलाः ज्ञानं लभन्ते. गम् अधिकं शत्रु बालिके चिन्तयतः. बालिके बालिका बालिके द्विवचने अस्ति स्त्रीलिङ्गे. गच्छन्ति एकवचनं गच्छन्त्यौ इति द्विवचनं. गच्छन्तौ पुल्लिङ्ग द्विवचनं. See how he is confusing you. That's why you have to say बालिके स्त्रीलिङ्ग द्विवचनं गच्छन्त्यौ इति उत्तरं भवति. वद अधिकं शत्रु बालकम् आकारयाम्. अत्र पश्यन्तु बालकम् इति पुल्लिङ्ग द्वितीया विभक्तौ अस्ति. तस्मात् अस्माभिः किं कर्तव्यं वदन्तं बालकम् आकारय इति भवति. धावधिकं शत्रु क्रीडकेन पथिकः आहतः. क्रीडकेन अत्र तृतीया विभक्ति एकवचनम् अस्ति. धावन् धावन्तौ धावन्तः धावन्तं धावन्तौ धावतः धावता. तृतीय विभक्ति एकवचने धावता क्रीडकेन पथिकः आहतः. श्रान्तः भू अधिकं शत्रु अरुणः स्वपिति. श्रान्तः अरुणः. श्रान्तः भवन् अरुणः स्वपिति इति अस्माभिः उत्तरं लेखनीयं भवति. एवम् अस्माभिः शत्रुप्रत्ययः स्त्रीलिङ्गे पुल्लिङ्गे नपुंसकलिङ्गे च ज्ञातः वर्तते.
सम्यक् पठन्तु, मनसि स्थापयन्तु। भवतु शुभदिनं, भवतु अनुदिनं, गृहे एव सन्तु, स्वस्थाः जीवन्तु। धन्यवादाः।